षोडशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ताये भक्ताः स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ता तमामताः। एतक्षरं निर्देशम् अव्यक्तपर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गते दुःखं देहवद्भिरवाप्यते। एतु सर्वाणि कर्माणि कुर्वन् सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागर भवामि न चिरात् पार्थ। मय्यावेशितचेतसां मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामेच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि तत्कर्मा परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि। मयि तदप्यशक्तोऽसि कर्तुम् मद्योगम् आश्रितः सर्वकर्म फलत्यागः ततः कुरु यथात्मवान्। श्रेयो हि ध्यानम् अभ्यासात् ध्यानं विशिष्यते ध्यानात् कर्म फलत्यागः त्यागात् शान्तिः अनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः। हर्षामर्षभयोद्वेगै मुक्तो यः स च मे प्रियः। अनपेक्षः सुचेर्दक्षः उदासीनो गतौ यतः सर्वारम्भपरित्यागी मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः। हर्षामर्षभयोद्वेगै मुक्तो यः स च मे प्रियः। अनपेक्षः सुचेर्दक्षः उदासीनो गतौ यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। न रुष्यति न द्वेष्टि न चोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् स मे प्रियः। न शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णः सुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमते भक्तिमान् मे प्रियो नरः। यतु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्परमात् भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। श्रीकृष्णार्पणमस्तु।